चादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधि साक्षिभूतं भावातीतं त्रिगुणसहितं सद्गुरुं तं नमामि सद्गुरुं तं नमामि। हरिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जजत्राः स्थिरैरङ्गैर्दृष्ट्वा गोंसस्तनुर्भिर्भ्यासेमहि देवहितं जदायुः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः सुशान्तिर्भवतु। हार्दिक आभार संरक्षक गुरुमा र साथसाथमा गण्डकी प्रदेश सरकारका माननीय मुख्यमन्त्री ज्यूबाट संयुक्त रूपमा कार्यक्रमको उद्घाटन भइरहेको छ।